दयागर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पद पंगजम् सुलभमेव कैवल्यदम् कदाहमभवं धियो विषयलम्पटोज्ञः कथम् चिदंबर महानटम् हृदि विचिन्तये संततम् न चास्मि कुशल स्मृतौ स्मृतिपुराण काव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहं नैव भोः कथं नु मयि भूभुजां भवतु हर्षपूरस्वतः चिदंबर महानटम् हृदि विचिन्तये त्वामहं नटेशसुरपूजितं तव तु कुञ्चिताङ्घ्रिं जनाः विचिन्त्य सकलेप्सितं समुपयन्ति भक्ता न किं कथं नु विषयोन्मुखः शिवकपर्दिनं सन्ततं चिदंबर महानटं हृदि विचिन्तये त्वामहं सदाशिव भवां स्मृतः क्षणिकतोऽपि सर्वार्तिः विना समयदेशकालः भाग्यहीनस्त्वयं त्वदीय परिचिन्तन रहित नष्टजन्मा सदा चिदंबर महानटं हृदि विचिन्तये त्वामहं त्वमेव जनको मम त्वमसि मे प्रसूरुन्मनाः त्वमेव सुहृदुत्तमः त्वमसि सूनुरादादयः भवन्तमगजाधिप त्रिदश सार्वभौमत्वकम् चिदंबर महानटम् हृदि विचिन्तये सन्ततम् मृकण्डुतनयम् पुरा शमनपाश सम्पीडितम् यदीय पदपङ्कजम् शरणमेवावापस्वकम् निहत्य यमुनाग्रजम् शिततमत्रिशूलेन तम् चिदंबर महानटम् हृदि विचिन्तये त्वामहम् उमासखचिदात्मकम् तव तु दिव्यरूपम् विभो हृदन्तरनिविष्टमहमपारयन् वीक्षितुम् उधैव विचरन् बहिर्व्यपनयं सकालं कदा चिदंबर महानटम् हृदि विचिन्तये त्वामहम् विमृश्य मयि किल्बिषान् अवधुनोत्ययम् नार्हति प्रकाममतिदुष्टधीः मम पदाब्जयो संश्रजम् इति क्षिपसि चेत् प्रभो कमुपयामि भीतस्त्वतः चिदंबर महानटम् हृदि विचिन्तये त्वामहम् जनाः कति कति त्रिगो सकल वेद सारात्मकम् पुरातन जनः कृते सुकृत वञ्चयैस्त्वाम् किल समर्च्य कृतिनो न किम् दुरितकृत् कथम् त्वामहम् चिदंबर महानटम् हृदि विचिन्तये त्वामहम् पतञ्जलि तपः फलम् मुनिजनौघ जीवातुकम् प्रपन्न जनकल्पकम् विधिहृदब्ज संवासिनम् सुपूजितमहर्निशम् श्रुतिपथैक निष्ठैर्द्विजैः चिदंबर महानटम् हृदि विचिन्तये त्वामकम् डमरुक मृग रोचेष्केशरोचिष्णुपाणिः दरहसित विरजन् मञ्जुलास्यम्बुजश्रीः दयाकर सभापते।